नित्यभूषा निगमशिरसान्निस्समोतुङ्गवार्ता कान्तो यस्याः कचविलितैः कामकोमाल्यरत्नैः सूक्ता यस्याः श्रुतिसुभगया सुप्रभाता धरित्री सैषा देवी सकलजननी सिञ्चितात्मामपाङ्गैः माता चे तुलसी पिता यदि तव श्रीविष्णुचित्तो महान् भ्राता चेदतिशेखरः प्रियदमः श्रीरङ्गदामायती ज्ञातारस्तनयाः न्येन संवर्तिताः गोना देवी कदन्त्वा मन्यसुलभासाधारणश्रीरसी कल्पादो हरिणा स्वयं जनहितं दृष्टेन सर्वात्मना प्रोक्तं स्वस्य च कीर्तनम् प्रपधनं स्मसे प्रसूनार्पणम् सर्वेषां प्रगटं वितातमनसिं श्रीदन्विनव्ये पुरे जादां वैदिकविष्णुचित्ततनयां बोधामुदारां स्तु आकून्तस्या आकुन्तस्यापरिष्क्रिया मनुपमा मासे चनुं चक्षुषो आनन्दस्या परम्परा मनुगुणामारामशैले श्रितुः धदुर्मध्यकिरीटकोटिघनिता स्वोचिश्च कस्तूरिका मान्या विभवां गोदामुदारां स्तु महा ोचिष्टा मालिका बन्धगन्धबन्धुरजिष्णवे विष्णुचित्ततनुजाये गोदाये नित्यमङ्गलं मातृसा किञ्चनत्राणभद्रकङ्कणपाणये विष्णुचित्ततनूजाये गोदाये नित्यमङ्गलम् श्रीमते विष्णुचित्तार्या मनोनन्दनहेतवे नन्दनन्दनसुन्दर्ये गोदाये नित्यमङ्गलं कर्कटे पूर्वफल्गूनां तुलसीकानमोद्भवाम् पाण्ये विश्वम्भरां गोदा वन्दे श्रीरङ्गनायकीम्